अंगमनार्धं रक्षसां कुरुघण्टारवन्तत्रा देवताः पान्दलाञ्छनो अपवित्रः पवित्रदा सर्वावस्था अङ्गतोपवा यस्परेत् पुण्डरीकाक्षं बाह्याभ्यं प्रसृतिः पुण्डरीकाक्षाय नमः। ओं गणानां त्वा गणपतिं हवामहे कविं कवीनापवस्त्रवस्तमो ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोऽधिपश्चेदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनेपति धीनामवित्रियवतु श्रीमहासरस्वत्यै नमः। ओं देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमोर्जन्दुहानाधे निर्वागस्मानपतिष्ठतैतो अयं मुहूर्तः सुमुहूर्तोऽस्तु। सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु। ओं आजन्याय केशवाय स्वाहा। ओं आजन्याय केशवाय स्वाहा। ओं नारायणाय स्वाहा। ओं माधवाय स्वाहा। हस्तं प्रक्षाल्य ओं आजन्याय केशवाय नमः। ओं नारायणाय नमः। ओं माधवाय नमः। ओं गोविन्दाय नमः। ओं विष्णवे नमः। ओं मधुसूदनाय नमः। ओं त्रिविक्रमाय नमः। ओं वामनाय नमः। ओं श्रीधराय नमः। ओं ऋषिकेशाय नमः। पद्मनाभाय नमः। ओं दामोदराय नमः। ओं संकृष्णाय नमः। ओं वासुदेवाय नमः। ओं प्रद्युम्नाय नमः। ओं अनिरुद्धाय नमः। ओं पुरुषोत्तमाय नमः। ओं मधोक्षजाय नमः। ओं नारसिंहाय नमः। ओं अच्युताय नमः। ओं जनार्दनाय नमः। ओं उपेन्द्राय नमः। ओं हरये नमः। ओं श्रीकृष्णाय नमः। ओं श्रीकृष्णपरब्रह्मणे नमः। ओं उत्तिष्ठन्तो भूतपिशाचाः यदुम्भारकाः तेषामविरोधेन ब्रह्मकर्म समारभे। ओं भूः ओं भुवः। ओं भूः ओं भुवः। ओं स्वः। ओं महः। ओं जनः। ओं तपः। ओं सत्यं। ओं तत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ज्योतिरसोऽमृतं ब्रह्म भूद्भुवस्सुवरो यजमानस्य उपात्तादृदक्षद्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने अभ्यदे मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धेष्वितवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोः दक्षिणदिग्भागे शैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे भगवत्सन्निधोऽस्मिन् वर्तमानव्यवहारेन्द्रमाणे श्री पराभवनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे दशम्यां वासरस्तु भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगा शुभकरण एवं गुणा विशेषण विशिष्टायां सुभद्रसौ श्रीमान् श्रीमतः स्यायजमान्यो यजमानस्य भारद्वाजगोत्रोद्भूष सुब्बाराव नामधेयस्य यजमानधरोपत्न्याः सीतारामनाम्ने यजमानस्य शाश्वतनित्य वैकुण्ठनिवासित्यर्थं यजमानस्य मनोहरं नाम्ने यजमानस्य शाश्वतनित्य वैकुण्ठनिवासित्यर्थं यजमानस्य मार्कण्डेय गोत्रोद्भूस्य वेङ्कटनागमल्लेश्वरी नाम्ने यजमानस्य शाश्वत देवालय परिपालाधिकारसित्यर्थं यजमानस्य यजमानसरदादिप्रियफलप्रसादत्यर्थं यजमान्यो यजमानस्य मम कौण्डिन्यगोत्रोद्भवस्य वनाधर्मणसत्यज्ञानमूर्तिनामधेयस्य धर्मपत्न्याः कल्याणी नाम्ने मम कुमारस्य मोहन श्रीनिवासमणिसाय प्रशान्तनामधेयस्य लक्ष्मी वेङ्कटनागश्री दुर्गासाय स्फूर्तिमानसा नाम्ने मम पिता यजमानस्य कौण्डिन्यगोत्रोद्भवस्य ब्रह्मशर्मनामधेयस्य यजमानस्य मम सहकुटुम्बानां क्षेमास्थैर्याधैर्या विजयाभय आयुः आरोग्यैश्वर्याभूत्यर्थं यजमान्यो यजमानस्य कौण्डिन्यगोत्रोद्भवस्य जितेन्द्र श्रीनिवास ब्रह्मशर्मनामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य सहकुटुम्बानां यजमानस्य संपूर्ण आयुष्य आरोग्य ऐश्वर्याभूत्यर्थमस्य यजमान्यो यजमानस्य पस्मोलगोत्रोद्भवस्य राममोहनराव नामधेयस्य प्रमीलानां यजमानस्य सहकुटुम्बानां यजमानस्य कुमारस्य श्रीनिवासराव नामधेयस्य दिव्यभारतीनां यजमानस्य चत्वीर्नामधेयस्य दोयल श्रीनिधि नामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य पस्मोलगोत्रोद्भवस्य नरेन्द्र नामधेयस्य दुर्गा सगुणकुमारीनां यजमानस्य सहकुटुम्बानां यजमानस्य ज्ञानां यजमानस्य देवांशनामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य संपूर्णायुष्याभूत्यर्थं यजमानस्य वसुनोर्लगोत्रोद्भवस्य नवीन कुमार नामधेयस्य काव्यानाम्नि यजमानस्य लेक्ष आव्यान् नामधेयस्य यजमानस्य सहकुटुंब ఏం కావాలన్నా చాక ఉడుకుల డబ్బా రామగుళ్ళ సీసా ఉంటుంది లేదంటే ఆ వినాయకుడి దగ్గర సెంటు బాట పన్నీర్ డబ్బా ఉంటుంది
यजमानस्य सहकुटुम्बानामस्य यजमान्यो यजमानस्य भास्वन्त ब्रह्मर्षिगोत्रोद्भवस्य बालगङ्गाधररावनामधेयस्य यजमानस्य धर्मपत्न्याः पद्मावतीनां यजमानस्य सहकुटुम्बानां यजमानस्य कुमारस्य मणिकण्ठशरत्कुमारनामधेयस्य यजमानस्य धर्मपत्न्याः यामिनीनां यजमानस्य लक्ष्ययोगाख्य नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानसंयो दाम्पत्यप्राप्त्यर्थं यजमानस्य शीघ्रमेव आचरित उद्योगमनस्थाय प्राप्त्य सम्पूर्ण आरोग्य प्राप्त्यर्थं यजमानस्य आर्कलगोत्रोद्भवस्य संजीवरेड्डिनामधेयस्य यजमानस्य धर्मपत्न्याः वरदक्ष्मीनां यजमानस्य साई वेङ्कटकृष्णारेड्डिनामधेयस्य यजमानस्य गायत्री ग्रानैट्स् एंड मार्बल्स नामधेयस्य यजमानस्य श्रीनिवासलु कांट्राक्ट वर्क्स नामधेयस्य यजमानस्य आचरित व्यापाराभूत्यर्थं यजमानस्य सहकुटुम्बानां यजमानस्य परमेश्वरगोत्रोद्भवस्य शिववीरा तरुण रेड्डी नामधेयस्य यजमानधर्मपत्न्याः दिला गायत्री रेड्डी नामधेयस्य यजमानस्य अन्यो नामपत्य प्राप्त्यर्थं यजमानस्य श्रीवत्सगोत्रोद्भवस्य जगदीश्वर कुमार नामधेयस्य यजमानस्य धर्मपत्न्याः वेङ्कटनागबालानां यजमानस्य सहकुटुम्बानां यजमानस्य कुमारस्य वेंकट सुब्रह्मण्य पवन चैतन्य नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य ज्या कुटुंबस्य जातकस्य सकलनिबाधा निवारणार्थे प्रसन्नाञ्जनेयस्वामी देवतानुग्रहेण संपूर्ण शारीरिक मानसिक आरोग्यता सिद्ध्यर्थं यजमानस्य काश्यपसगोत्रोद्भवस्य रमाकुमारीनां यजमानस्य कुमारस्य लक्ष्मीप्रसन्नकुमार नामधेयस्य यजमानधर्मपत्न्याः यजमानस्य धर्मेन्द्र साई कुमार नामधेयस्य यजमानधर्मपत्न्याः यजमानस्य सहकुटुम्बानां यजमानस्य जनकराळगोत्रोद्भवस्य यजमानस्य शिवरामकृष्ण नामधेयस्य यजमानस्य कुमारस्य हेमवर्धन नामधेयस्य शरण्यानां यजमानस्य समस्त विद्याप्राप्त्यर्थं पूर्वमेधाशक्तिप्राप्त्यर्थं यजमानस्य सहकुटुम्बानां यजमान्यो यजमानस्य कर्नूलगोत्रोद्भवस्य अब्बुलनामधेयस्य यजमानस्य पुष्पे नक्षत्रजातकस्य यजमान श्रीदेवीनां यजमानस्य साई अखिलानां ह्रीं साई रोषणीनां यजमानस्य सहकुटुम्बानां यजमान्यो यजमानस्य विष्णुगोत्रोद्भवस्य शान्तिकुमाररेड्डिनामधेयस्य नीरजानां यजमानस्य सप्तलानां यजमानस्य विश्वनाथनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य कलवगल्लगोत्रोद्भवस्य बलरामरेड्डिनामधेयस्य यजमानस्य अनुराधानां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्याभिवृद्ध्यर्थं यजमानस्य रेचलगोत्रोद्भवस्य दुर्गा भवानीनां यजमानस्य आरुद्रा नक्षत्रे तृतीय चरणे मधुरास्य जातकस्य कर्मे कल्याण प्राप्त्यर्थेन यजमानस्य चन्द्रालगोत्रोद्भवस्य राजकुमार नामधेयस्य श्रीलक्ष्मीनां यजमानस्य कुमारस्य प्रशस्तधस्तनामधेयस्य द्वितीतारानां यजमानस्य यजमानस्य सहकुटुम्बानां यजमानस्य शीघ्रमेव प्रशस्तनामधेयस्य यजमानस्य शीघ्रमेव उन्नतवैद्यविद्याप्राप्त्यर्थेन यजमानस्य पुत्रिकाः यजमानस्य शीघ्रमेव समस्त उन्नतविद्याप्राप्त्यर्थं यजमानस्य सहकुटुम्बानां यजमानस्य ताडिबल्लगोत्रोद्भवस्य महेन्द्रनामधेयस्य लावण्यानां यजमानस्य कुमारस्य मनोजनामधेयस्य शीघ्रमेव उद्योगप्राप्त्यर्थेन रोहन्नामधेयस्य यजमानस्य शीघ्रमेव उन्नतविद्याधिकारामोदप्राप्त्यर्थेन यजमानस्य सहकुटुम्बानां दासनाळगोत्रोद्भवस्य नितीश चौधरीनामधेयस्य यजमानस्य आमुक्ता संगमित्रनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य शीघ्रमेव न्यायाधिकारपदवियोगप्राप्त्यर्थेन यजमानस्य भारतीदेवीनां यजमानस्य शीघ्रमेव सम्पूर्णारोग्यप्राप्त्यर्थं ज्योत्सनानां सम्पूर्णारोग्यप्राप्त्यर्थं यजमानस्य पविळपलगोत्रोद्भवस्य बालाजीनामधेयस्य पल्लवीनां सायमयुगानां यजमानस्य नरसिंहारावनामधेयस्य श्रीलक्ष्मीनां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य विष्णुगोत्रोद्भवस्य रजतनामधेयस्य यजमानस्य रोहिणी नक्षत्रे वृषभराश्जातकस्य अतिशीघ्रमेव कल्याणप्राप्त्यर्थेन यजमानस्य विवाहकार्येण सकल प्रतिबन्धकपीडा निवारणार्थे यजमानस्य आर्यकल्लगोत्रोद्भवस्य भास्कररेड्डिनामधेयस्य चन्द्रावतीनां यजमानस्य शिवतेजारेड्डिनामधेयस्य यजमानस्य शीघ्रमेव समस्त उद्योगप्राप्त्यर्थेन यजमान शीघ्रमेव स्वगृहयोगप्राप्त्यर्थं यजमानस्य इष्टकाम्यार्थमस्ति यजमान्यो यजमानस्य साण्ड्यरसगोत्रोद्भवस्य सुब्रह्मण्य कृष्णप्रसादनामधेयस्य धातृश्रीनां यजमानस्य ऊर्ध्वीच श्रीकृष्णकार्तिकेयनामधेयस्य कौण्डिन्यानां यजमानस्य माताः यजमानस्य मानसकुसुकुमारीनां यजमानस्य रघुरामचन्द्रनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य सुब्रसगोत्रोद्भवस्य हेमचन्द्रनामधेयस्य विजयलक्ष्मीनां यजमानस्य सन्दीपनामधेयस्य श्रीलतानां ह्रीं उमेयश्रीस्वेच्छानां यजमानस्य ईश्वरसायचन्द्रनामधेयस्य साई जाह्नवीनां यजमानस्य केन्द्रश्री साई नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्याभिवृद्ध्यर्थं यजमानस्य विप्पलगोत्रोद्भवस्य किशोररेड्डिनामधेयस्य उदयलक्ष्मीनां यजमानसकल सम्पूर्ण शारीरिक मानसिक आरोग्यदार्ढ्यर्थेन यजमानस्य नूतन स्वगृहेण सकल नरघोषपीडा निवारणार्थे सम्पूर्णायुष्याभिवृद्ध्यर्थं यजमानस्य
विनगलगोत्रोद्भवस्य अविनाशनामधेयश्च प्रगतीनां यजमानस्य योगेश्वरनामधेयश्च समस्त विद्याप्राप्त्यर्थं यजमानस्य अन्योन्दाम्पत्यप्राप्त्यर्थम् आचरित विदेशे उद्योगेन वर्धस्थायि प्राप्त्यर्थेन यजमानस्य कुण्डिलगोत्रोद्भवस्य धार्मिकेश्वरनामधेयश्च द्रवतीनां शीघ्रमेव सन्तानप्राप्त्यर्थेन यजमानस्य सकलगर्भस्थजनितदोषविडापरिहारार्थे सम्पूर्णायुष्यापच्युतं यजमानस्य पविपलगोत्रोद्भवस्य उमादेवीनां यजमानस्य कुमारस्य हरिवेङ्कटपृथ्वीनामधेयश्च यजमानस्य अतिशीघ्रातिशीघ्रमेव उन्नत उद्योगप्राप्त्यर्थेन यजमानस्य उन्नत विद्या उद्योगप्राप्त्यर्थेन सकलकार्यानुकूलिता सर्वत्राधिपतिफलप्रसाद्यतं यजमानस्य शिरसालगोत्रोद्भवस्य श्रीनिवासनामधेयश्च सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य केशव वेङ्कटसायनामधेयश्च अतिशीघ्रमेव आचरित उद्योगनिमतस्थायि प्राप्त्यर्थं सम्पूर्ण आरोग्यप्राप्त्यर्थं शीघ्रमेव कल्याणप्राप्त्यर्थं यजमानस्य वेङ्कटवैष्णवीनां यजमानस्य आचरित उद्योगनिमतस्थायि प्राप्त्यर्थेन यजमानस्य शीघ्रमेव कल्याणप्राप्त्यर्थं लक्ष्मीसाम्राज्यनां सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य पद्मसिन्धुमहर्षिगोत्रोद्भवस्य रामकृष्णामधेयश्च सत्यवाणीनां हरिश्रीनिवासनामधेयश्च चिन्नारीनां मोहितासान्वीनां वंशीकृष्णामधेयश्च यजमानस्य शीघ्रमेव कल्याणप्राप्त्यर्थेन यजमानस्य मोहितासान्वीनां सकलबालारिष्टदोषपरिहारार्थे हरिश्रीनिवासनामधेयश्च चिन्नारीनां अन्योन्दाम्पत्यप्राप्त्यर्थं यजमानस्य विप्पलालगोत्रोद्भवस्य अशोककुमारनामधेयश्च शिवनागवेङ्कट त्रिवेणीनां यजमानस्य वेङ्कटरुद्रांशनामधेयश्च कार्तिकेयनामधेयश्च सत्यस्कन्धरामनामधेयश्च यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापच्युतं यजमानस्य सहकुटुम्बानां यजमानस्य अत्रैसगोत्रोद्भवस्य नागेन्द्रकुमारनामधेयश्च यजमानस्य सूर्यकुमारीनां यजमानस्य एकदधनकार्तिकनामधेयश्च यजमानस्य एकशnkौशिकनामधेयश्च यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापच्युतं यजमानस्य मनोभिषसिद्धमस्य यजमानस्य यजमानस्य जनकनालगोत्रोद्भवस्य राजाबाबुनामधेयश्च यजमानधर्मपत्न्याः श्रीदेवीनां सम्पूर्ण आयुष्यारोग्यैश्वर्याभिवृद्ध्यर्थमस्य यजमानस्य तेजल्लगोत्रोद्भवस्य वेणुगोपालनामधेयश्च रमणीनां यजमानस्य सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य मुनिगट्टगोत्रोद्भवस्य शिवसत्यनारायणनामधेयश्च देवीसुधानां अदितीनां यजमानस्य समस्त उन्नत विद्याप्राप्त्यर्थेन यजमानस्य अपूर्वमेधाशक्तिप्राप्तिद्वारा सकलविद्याप्राप्त्यर्थं यजमानस्य शिवसत्यनारायणनामधेय देवीसुधानां सम्पूर्ण आरोग्यप्राप्त्यर्थं यजमानस्य आचरित उद्योगेन वर्धस्थायि प्राप्त्यर्थेन यजमानस्य रौकलगोत्रोद्भवस्य जगन्मोहनरावनामधेयश्च विघ्नेश्वरीनां यजमानस्य कुमारस्य हर्षसायनामधेयश्च अतिशीघ्रमेव उन्नत उद्योगप्राप्त्यर्थेन यजमानस्य क्रमे कल्याणप्राप्त्यर्थं यजमानस्य मुट्टनाळगोत्रोद्भवस्य वेङ्कटभूपतनाडनामधेयश्च विजयलक्ष्मीनां वेङ्कटसाय सञ्जीवनाडनामधेयश्च साई प्रियाङ्कानां प्रियांशनन्दननामधेयश्च यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य इष्टकाम्यार्थफलसिद्ध्यर्थमस्य यजमानस्य मेडिपल्लगोत्रोद्भवस्य वेङ्कटरमेशबाबुनामधेयश्च यजमानस्य भुवनेश्वरीनां वेङ्कटसाई भार्गवनामधेयश्च श्रीमेखलानां देवांशु श्रीसायनामधेयश्च सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य कोटेश्वरम्मनां सम्पूर्ण ज्ञानवैराग्यप्राप्त्यर्थे भक्तिज्ञानवैराग्यप्राप्त्यर्थं यजमानस्य मामिडालगोत्रोद्भवस्य बालराजनामधेयश्च वेङ्कटसन्तोषलक्ष्मी भवानीनां यजमानस्य आचरित उद्योगेन मृतस्थायि प्राप्त्यर्थेन यजमानस्य सकल मनोवांछितार्थं सम्पूर्ण आरोग्य प्राप्त्यर्थं यजमानस्य गोहनेशनामधेयश्च जियांशुनामधेयश्च समस्त उन्नत विद्या प्राप्त्यर्थेन यजमानस्य ताडिपल्लगोत्रोद्भवस्य कृष्णबालानामधेयश्च लक्ष्मीश्वासानां यजमानस्य सम्पूर्ण आरोग्य प्राप्त्यर्थेन समस्त विद्या प्राप्त्यर्थेन यजमानस्य पिप्पलगोत्रोद्भवस्य साम्राज्यनां यजमानस्य सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य सनकसनन्दनगोत्रोद्भवस्य राजलक्ष्मीनां साई श्रीनिवासनामधेयश्च शशिकलानां यजमानस्य सहकुटुम्बानां महावीरनामधेयश्च महती प्रियानां सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य भारद्वाजगोत्रोद्भवस्य इन्दिरानां यजमानस्य सम्पूर्ण आरोग्यप्राप्त्यर्थं शिवरामनामधेयश्च अर्चनानां श्रीश्चन्द्रनामधेयश्च अनिश्चन्द्रनामधेयश्च यजमानस्य सहकुटुम्बानां यजमानस्य मैत्रेयसगोत्रोद्भवस्य केशवप्रसादनामधेयश्च लक्ष्मीराजेश्वरीनां यजमानस्य यशवन्तकालीप्रसादनामधेयश्च हितवृन्दानां यजमानस्य मनोभिषच्युतं सकलकार्यानुकूलिताश्चित्तं यजमानस्य ग्रंथशिलगोत्रोद्भवस्य मोहनकालीप्रसादनामधेयश्च कृष्णहिमजानां सकलमे सन्तानप्राप्त्यर्थं अन्योन्दाम्पत्यप्राप्त्यर्थं यजमानस्य उतकालगोत्रोद्भवस्य केशवप्रसादनामधेयश्च धर्मपत्न्याः यजमानस्य झान्सीनां यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य पटिकशिलगोत्रोद्भवस्य गोविन्दयनामधेयश्च यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यारोग्यैश्वर्याभच्युतं यजमानस्य
भारद्वाज गोत्रोद्भवस्य सुब्रह्मण्यन नामधेयस्य अनितानां ह्रीं अनेश नामधेयस्य अखिल नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्धिर्यजमानस्य अनेश नामधेयस्य अखिल नामधेयस्य यजमानस्य समस्त उद्योगप्राप्त्यर्थेन यजमानस्य मार्कण्डेय गोत्रोद्भवस्य विजयकुमार नामधेयस्य झांसी नाम यजमानस्य शीघ्रमेव यजमानस्य कुमारस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापुत्रतम यजमानस्य अन्योनदाम्पत्य प्राप्त्यर्थम यजमानस्य गोगुनालगोत्रोद्भवस्य मंजुलानां यजमानस्य कौशिकनामधेयस्य यजमानस्य क्रमे कल्याण प्राप्त्यर्थेन यजमानस्य विवाह प्रतिबंधक पीडा निवारणार्थे यजमानस्य रोहितानां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापुत्रतम यजमानस्य भर्ता सह सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापुत्रतम यजमानस्य यजमानस्य इष्टकाम्यात्यर्थम यजमानस्य वैद्य विद्या पारंगतार्थम यजमानस्य अर्धसगोत्रोद्भवस्य साई अभिनव नामधेयस्य साई अमित नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापुत्रतम यजमानस्य नाभिलगोत्रोद्भवस्य साई निखिल नामधेयस्य साई प्रीतीनां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थम यजमानस्य कोविलसिरगोत्रोद्भवस्य चैतन्यकुमार नामधेयस्य राधामणि महालक्ष्मी नाम्ने महाश्विन नामधेयस्य जयंत नरसिंह नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्ध्यर्थमस्य यजमान्यो यजमानस्य पल्ललगोत्रोद्भवस्य रमणम्म नाम्ने यजमानस्य वेंकटेश नामधेयस्य शिवकुमारी नाम्ने यजमानस्य लितेश नामधेयस्य यजमानस्य कुमारस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्ध्यर्थम यजमानस्य जनकनालगोत्रोद्भवस्य धनलक्ष्मी नाम्ने यजमानस्य कुमारस्य रमेश बाबू नामधेयस्य दीप्ति नाम्ने राहुल श्रीवत्स नामधेयस्य चेतन श्रीवत्स नामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य पद्मशिष्टगोत्रोद्भवस्य वेंकटनागमल्लेश्वर नामधेयस्य रमादेवी नाम्ने साई राघवेंद्र कुमार नामधेयस्य देवकी लक्ष्मी सहासने नाम्ने समस्त विद्या प्राप्त्यर्थेन आचरित व्यापाराभुच्यर्थम श्री राघवेंद्र सकलिष्टोस नामधेयस्य आचरित व्यापाराभुच्यर्थेन यजमानस्य पद्मशिष्टगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य ज्ञानलक्ष्मी प्रसन्न नाम्ने यजमानस्य दत्तसाई रामकृष्ण नामधेयस्य समस्त विद्या प्राप्त्यर्थम यजमानस्य बुद्धिस्तत्व प्राप्त्यर्थम आचरित व्यापाराभुच्यर्थम यजमानस्य सकल आरोग्य प्राप्त्यर्थेन यजमानस्य पविबलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य नागलक्ष्मी नाम्ने धीरस्साई नामधेयस्य मानसा नाम्ने समस्त विद्या प्राप्त्यर्थेन यजमानस्य संपूर्ण आरोग्य प्राप्त्यर्थ मातृशगोत्रोद्भवस्य कृष्णाराव नामधेयस्य जयश्री नाम्ने यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्ध्यर्थमस्य यजमान्यो गंधंగా వస్తుంది వేసుకో కొద్దిగానే ఉంది यजमानस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य भार्गव नामधेयस्य राजीव कृष्ण नामधेयस्य पल्लवीनां यजमानस्य शीघ्रमेव सन्तानपरां भार्गव राजीव कृष्ण नामधेयस्य यजमानस्य पल्लवीनां यजमानस्य अतिशीघ्रमेव सन्तानप्राप्त्यर्थेन यजमानस्य सकलगर्भस्थजनितदोषपरिहारार्थे रत्नबालगोत्रोद्भवस्य विजयलक्ष्मीनां यजमानस्य वेंकटरामचंद्रारेड्डी नामधेयस्य मुक्तानां वेदानां यजमानस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य रमादेवी नाम्ने यजमानस्य कुमारस्य सुधेश स्वरूप नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्याभिवृद्ध्यर्थम यजमानस्य वसिष्ठगोत्रोद्भवस्य षण्मुख साई प्रदीप नामधेयस्य रम्यवल्ली नाम्ने यजमानस्य श्रेयान् षण्मुख नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्ध्यर्थम यजमानस्य वैमपल्लगोत्रोद्भवस्य सुभदास नामधेयस्य मालतीनां यजमानस्य कार्तिक नामधेयस्य हिमबिन्दु नाम्ने अवनी नाम्ने यजमानस्य सम्पूर्ण शारीर मानसिक आरोग्यदार्थम यजमानस्य ऋणबाधानिवृत्त्यर्थम यजमानस्य आचरित उद्योगनिमित्तस्थायी प्राप्त्यर्थेन मनोज नामधेयस्य अमीषा नाम्ने अतिशीघ्रमेव संतान प्राप्त्यर्थेन यजमानस्य नाभिल्लगोत्रोद्भवस्य सुब्बाराव नामधेयस्य यजमानधर्मपत्न्याः सूर्यकुमारी नाम्ने सम्पूर्ण शारीर मानसिक आरोग्यदार्थम यजमानस्य पुत्रिका ज्ञानदुर्गा नागज्योति नाम्ने वैवाहिक जीवितेन सकल विवाद परिष्कारार्थेन यजमानस्य मनोभिषुत्यर्थम यजमानस्य इनकालगोत्रोद्भवस्य नागेन्द्र कुमार नामधेयस्य लक्ष्मी साम्राज्य नाम्ने यजमानस्य नीरसाई प्रियांका नाम्ने यजमानस्य पवन साई प्रवीण नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्ध्यर्थम यजमानस्य जज्ञानगोत्रोद्भवस्य नरसिंहाराव नामधेयस्य कृष्णकुमारी नाम्ने यजमानस्य वेंकटांजनेय प्रसाद बाबू नामधेयस्य यजमानस्य कांडी नाम्ने मुरळीकृष्ण नामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य कोनोळगोत्रोद्भवस्य वेंकटसुब्बम्म नाम्ने यजमानस्य कुमारस्य गोपी नामधेयस्य यजमानधर्मपत्न्याः यजमानस्य वेंकटेश्वर नामधेयस्य यजमानधर्मपत्न्याः यजमानस्य सहकुटुम्बानां यजमानस्य कोनोळगोत्रोद्भवस्य लक्ष्मीनारायण नामधेयस्य नागसुजाता नाम्ने वेंकटराजेश नामधेयस्य शीघ्रमेव कल्याणप्राप्त्यर्थेन यजमानस्य गर्भश्रीगोत्रोद्भवस्य नागेश्वर नामधेयस्य शारदा नाम्ने यजमानस्य अन्योन्यदाम्पत्यप्राप्त्यर्थेन यजमानस्य शीघ्रमेव कन्यादानयोगप्राप्त्यर्थं यजमानस्य पुत्रिका तेजस्विनी नाम्ने अतिशीघ्रमेव कल्याणप्राप्त्यर्थेन यजमान सकलकार्यानुकूलता सर्वत्रातिपूजित्यर्थं यजमानस्य
गोपीचन्द्रनामधेयस्य चरितवा व्यापारेण सर्वत्रादिकुले फलप्रसादचतुर्यजमानस्य मृदुनलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य यजमानधर्मपत्न्याः रमादेवी नाम्ने यजमानस्य साई वेङ्कटरावनामधेयस्य यजमानस्य विजयदुर्गानाम्ने ऋषितारायनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य कटकसलगोत्रोद्भवस्य वेङ्कटश्रीनिवासरावनामधेयस्य हेमन्तकुमारनामधेयस्य अर्नाथबाबुनामधेयस्य ऋत्विकनागसाय नामधेयस्य यजमानस्य नागेश्वरनामधेयस्य विजयलक्ष्मीनाम्ने यजमानस्य सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य आत्रेयसगोत्रोद्भवस्य अनन्तुनामधेयस्य यजमानस्य वेङ्कटशिवसाई चन्द्रभानुनामधेयस्य यजमानस्य चैत्रकार्तिकनामधेयस्य श्री हयग्रीव आत्रेयचन्द्रनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य वेङ्कट यजमानस्य यारण् यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य वेङ्कटशशाङ्कनामधेयस्य वेङ्कट पद्मजाफणीनां यजमानस्य अतिशीघ्रमेव सन्तानप्राप्त्यर्थेन यजमानस्य अन्योन्य दाम्पत्य బేసన్ తెచ్చుకొని బేసన్లో పెట్టుకోండి బేసన్ నీళ్లు తెచ్చుకోండి ఆకులు కడగండి డస్ట్గా ఉంటాయి यजमानस्य एतमुकलगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य शिवाञ्जलीनां यजमानस्य वेङ्कटकिरणकुमारनामधेयस्य लक्ष्मीभारतीनां पवीन्नामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य यजमानस्य साई बिजराजनामधेयस्य साई तेजश्रीनां यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्य आरोग्यैश्वर्यापत्यर्थं यजमानस्य मनोभिष्टत्यर्थं समस्तविद्याप्राप्त्यर्थम् अस्य यजमान्यो यजमानस्य काश्यपसगोत्रोद्भवस्य यजमानस्य वेङ्कटेश्वरनामधेयस्य काश्यपसगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य साई लतानां यजमानस्य तेजस्नामधेयस्य श्रद्धानां यजमानस्य सहकुटुम्बानां यजमानस्य श्रद्धानां यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यापत्यर्थं यजमानस्य जाब्रेसगोत्रोद्भवस्य सत्यनारायणनामधेयस्य श्रीलक्ष्मी कृष्णवेणीनां यजमानस्य माधवीनां धातृश्रीफणेश्वरीनां यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य पल्ललगोत्रोद्भवस्य श्रीनिवासनामधेयस्य यजमानधर्मपत्न्याः शिवलक्ष्मीनां यजमानस्य भार्गवीनां यजमानस्य यज्ञप्रियानां यजमानस्य बालाजीनामधेयस्य राघवेन्द्रनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य मनोवाञ्छिताशत्यर्थं यजमानस्य पत्तनालगोत्रोद्भवस्य शिवनागेश्वरनामधेयस्य गौरीनां यजमानस्य कुमारस्य वेङ्कटरवितेजनामधेयस्य रागसाई पूर्णिमानां यजमानस्य सम्पूर्ण आयुष्यारोग्यैश्वर्यापत्यर्थम् आचरित उद्योगनिमृतस्थायी प्राप्त्यर्थेन मार्कण्डेयमहर्षिगोत्रोद्भवस्य वीरनारायणनामधेयस्य शारदादेवीनां वेङ्कटकोटेश्वरनामधेयस्य वेङ्कटलक्ष्मीनां श्रीकरीनां सूर्यदेवनामधेयस्य वीराञ्जनेयवरप्रसादनामधेयस्य गौतमीनां यजमानस्य माधवीलतानां यजमानस्य अतिशीघ्रमेव यजमानस्य वेङ्कटाष्टोष्णामधेयस्य यजमानस्य लास्यश्रीनां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य उल्लट्लगोत्रोद्भवस्य विठोपाचतुर्नामधेयस्य पद्मजानां भीमलिङ्गविनाशनामधेयस्य हितांशुसाई नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य विनुकोण्डगोत्रोद्भवस्य राजेशनामधेयस्य सितेजानां अद्विकानां यजमानस्य द्वितीयसन्तानप्राप्त्यर्थेन सकलगर्भस्थजन्तदोषपीडापरिहारार्थे बहुगुणगोत्रोद्भवस्य उदयभास्करनामधेयस्य वेङ्कटसुब्रह्मणां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यापत्यर्थं यजमानस्य पगिडिपल्लगोत्रोद्भवस्य रामरेड्डिनामधेयस्य धनलक्ष्मीनां यजमानस्य अञ्जनीनां यजमानस्य चैतन्यसुभाषनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिवृद्ध्यर्थं यजमानस्य जनकनाळगोत्रोद्भवस्य अर्जुनानामधेयस्य श्रीदेवीनां यजमानस्य कुमारस्य तेजसायीनामधेयस्य अतिशीघ्रमेव उद्योगप्राप्त्यर्थेन यजमानस्य विविधस्थिरत्वप्राप्त्यर्थं विप्रलगोत्रोद्भवस्य पार्थसारथनामधेयस्य गङ्गाविजयलक्ष्मीनां यजमानस्य श्यामलकिशोरनामधेयस्य डूण्डी फणिवैष्णवनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य यनशट्लगोत्रोद्भवस्य वनजम्मनां यजमानस्य अश्विनक्षत्रजातकस्य यजमानस्य यनशट्लगोत्रोद्भवस्य राघवेन्द्रप्रसादनामधेयस्य नागरेखानां यजमानस्य सहकुटुम्बानां यजमानस्य मनोभिष्टसिद्ध्यर्थं यजमानस्य यजमानस्य यनशट्लगोत्रोद्भवस्य त्रिविक्रमनामधेयस्य श्रीलक्ष्मीनां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य यनशट्लगोत्रोद्भवस्य कृष्णप्रतीक्षायनामधेयस्य माधव अद्वैतनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्यापत्यर्थं यजमानस्य यनशट्लगोत्रोद्भवस्य प्रीतरामनामधेयस्य पौरभद्रांशजातकस्य यजमानस्य प्रसन्नाञ्जनेयस्वामी देवतानुग्रहत्यर्थं यजमानस्य परिकटगोत्रोद्भवस्य कृष्णानामधेयस्य रुक्मिणीनां यजमानस्य नयहानां सात्विकनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभिः
वृद्ध्यर्थम यजमानस्य माधव महर्षिगोत्रोद्भवस्य रामशास्त्रनामधेयस्य भिक्षावतीनां यजमानस्य कामेश्वरराव नामधेयस्य राधिकानां श्रीनिवासराव नामधेयस्य उमादेवीनां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्याभुच्यर्थम यजमानस्य पौलुषश्रीगोत्रोद्भवस्य रमेश नामधेयस्य भारतीनां उज्ज्वलभानु नामधेयस्य विवाहप्राप्त्यर्थेन यजमानस्य सहकुटुम्बानां यजमानस्य मैत्रेयसगोत्रोद्भवस्य लक्ष्मी मनोहर नामधेयस्य व्यापाराप्त्यर्थेन हेमलतानां सम्पूर्णारोग्यप्राप्त्यर्थं यजमानस्य धरणे बृन्दनामधेयस्य यजमानस्य आचरित उद्योगेन वनतस्थाये प्राप्त्यर्थेन तस्य कल्याणप्राप्त्यर्थं यजमानस्य चन्द्रकाली प्रसादबाबु नामधेयस्य उन्नतविद्याप्राप्त्यर्थं जीवितस्थिरत्वप्राप्त्यर्थं यजमानस्य नीलालगोत्रोद्भवस्य अप्पाराव नामधेयस्य भारतीनां रवीन्द्रनामधेयस्य भार्गवीनामधेयस्य योगेश्वर नामधेयस्य यजमानस्य सहकुटुम्बानामस्य यजमान्यो यजमानस्य निम्मलगोत्रोद्भवस्य पद्मानां श्रीकान्तनामधेयस्य यजमानस्य हरिणीनां यजमानस्य वल्लिकानां यजमानस्य श्री सूर्य वेंकटतनुष्नामधेयस्य यजमानस्य सहकुटुम्बानां जनकनाळगोत्रोद्भवस्य शिवकुमार नामधेयस्य श्वेतानां यजमानस्य त्रिलोचन नामधेयस्य लितिकानां यजमानस्य सहकुटुम्बानां यजमानस्य जनकनाळगोत्रोद्भवस्य राजाबाबु नामधेयस्य श्रीदेवीनां श्रीलक्ष्मीधरतमनां साईगोपी नामधेयस्य यजमानस्य सहकुटुम्बानां कम्बिनाळगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य रजनीनां मल्लिका सायश्रीनां आकांक्षा नामधेयस्य आरीज्वल्लिकोविंजरस नामधेयस्य आचरित व्यापाराभूत्यर्थं यजमानस्य इष्टकाम्यार्थवत्यर्थं यजमानस्य मनोभीष्टसिद्ध्यर्थमस्य यजमान्यो यजमानस्य यजमान्यो यजमानस्य तेजल्लगोत्रोद्भवस्य वेणुगोपाल नामधेयस्य रमणीनां यजमानस्य सहकुटुम्बानां यजमानस्य मार्कण्डेयगोत्रोद्भवस्य श्रीकान्त नामधेयस्य शालिनीनां यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्याभुच्यर्थं यजमानस्य वेणुपल्लगोत्रोद्भवस्य वेङ्कय्य नामधेयस्य शकुन्तलानां यजमानस्य सहकुटुम्बानां यजमानस्य इष्टकाम्यार्थमस्य यजमान्यो यजमानस्य सुवर्णसगोत्रोद्भवस्य कृष्णतेज नामधेयस्य यजमानस्य साईकीर्तीनां यजमानस्य सर्वाणी नामधेयस्य यजमानस्य कियाना नामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य सानकसगोत्रोद्भवस्य साईश्रुतीनां यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्याभुच्यर्थం ఏమండి శారద గారు ఇగో 2 అరటిపళ్ళు కాస్త ఆవుకు పెట్టేసిరండి వచ్చిందిగా గోమాత యజమానస్య కౌండన్య ఈ 2 అరటిపళ్ళు తీసుకెళ్ళి ఆవుకు పెట్టేసిరండి यजमानस्य कौण्डिन्यगोत्रोद्भवस्य प्रशान्तनामधेयस्य यजमानस्य किरण्मयी नामधेयस्य प्रशान्तनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्य आरोग्य ऐश्वर्याभूत्यर्थं यजमानस्य इष्टकाम्यार्थफलत्यर्थं समस्त उद्योगप्राप्त्यर्थेन यजमानस्य पमिबलगोत्रोद्भवस्य बालकोटेश्वरराव नामधेयस्य यजमानस्य लक्ष्मीसाम्राज्यनां यजमानस्य वेङ्कटसौरङ्गाराव नामधेयस्य यामिनीनां यजमानस्य वेङ्कटहिरण्यनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्यारोग्यैश्वर्याभुच्यर्थं यजमानस्य रेचल्लगोत्रोद्भवस्य शिवशङ्करनामधेयस्य हेमवीरवेङ्कटसायशक्तिरुद्रांशनामधेयस्य गुणेशनामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्णायुष्याभुच्यर्थं यजमानस्य कोडिगोत्रोद्भवस्य विष्णुवर्धन रेड्डी नामधेयस्य श्रीदिव्या माधुरीनां यजमानस्य शिखरमेव सन्तानप्राप्त्यर्थेन प्रसन्नाञ्जनेय स्वामी देवतानुग्रहचित्तमस्य यजमान्यो यजमानस्य जनकनाळगोत्रोद्भवस्य तुलसी प्रसन्ननां यजमानस्य भक्तिज्ञानवैराग्यप्राप्त्यर्थेन सम्पूर्ण आयुष्यारोग्यैश्वर्याभिवृद्ध्यर्थं यजमानस्य पुलिपालगोत्रोद्भवस्य हेमन्तकुमार रेड्डी नामधेयस्य यजमानस्य सहकुटुम्बानां सम्पूर्ण आयुष्यारोग्यैश्वर्याभुच्यर्थं यजमानस्य तथैकरमे जीवितस्थिरत्वप्राप्त्यर्थेन उन्नत उद्योगप्राप्त्यर्थेन यजमानस्य सर्वेषां मया पूजा संकल्पितभक्तजनानां च सम्पूर्ण आयुष्य आरोग्य ऐश्वर्याभुच्यर्थं यजमानस्य नित्य धनकनक वस्तुवाहन अष्टैश्वर्याभुच्यर्थं यजमानस्य सर्वेषां मया पूजा संकल्पितभक्तजनानां च यजमानस्य जन्मलग्नवशात् जन्मराशिवशात् नामलग्नवशात् नामराशिवशात् नक्षत्रलग्नवशात् नक्षत्रराशिवशात् ये ग्रहाः रिष्टस्थानेषु स्थिताः स्थैः क्रियमाण कृष्यमाण वर्तमान वर्तिष्यमाण सूचित भावित आगामित प्रारब्ध जनित ये ग्रहाः अरिष्टस्थानेषु स्थिताः अत्यन्तानुकूलस्य सकलकार्यानुकूलिता सर्वत्रादिविजयफलप्रसाच्यतमसा श्रीप्रसन्नाञ्जनेयस्वामी देवतानुग्रहेण हनुमत जयंती पर्वदिनेन प्रसन्नाञ्जनेयस्वामी देवता संपूर्ण अनुग्रहफल प्रसादचित्तं यजमान सर्वेषां मया पूजा संकल्पभक्तजनानां च संपूर्ण शारीरिक मानसिक आरोग्यदाचित्तं यजमानस्य सकलकार्यानुकूलिता सर्वत्रादिविजयफल प्रसाच्यतं यजमानस्य प्रधान्योन ब्राह्मण सहायन प्रसन्न आंजनेय स्वामी देवता प्रीत्यर्थे एकादशवार मनसुक्त पारायण पूर्वक अभिषेक पूर्वक यथाशक्ति नागवल्ली दलार्चना महं करिष्ये।
తదం కలశారాధనం కరిష్యే కలశేకరణ పుష్పాక్షేర్భ్యచ్చ కలశోపరిగంధనధాయ ఇటు పెట్టి ఆ స్టాండ్ ఇటు పెట్టాను జాగ్రత్త ఇటు పెట్టి